ॐ शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये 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 यद्विरदवक्त्राद्या यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततम् विघ्नं निघ्नन्ति सततम् विश्वक्सेनं तमाश्रये विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच युधिष्ठिर उवाच किमेकं दैवतं लोके किमेकं
दैवतं लोके किमेकं दैवतं लोके किं वाप्येकं परायणम् किं वाप्येकं परायणम् किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः स्तुवन्तः कं कमर्चन्तः स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् प्राप्नुयुर्मानवाः शुभम् प्राप्नुयुर्मानवाः शुभम्